नमस्कारः स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे अहम् अस्मि यशी भारद्वाजः सम्प्रति अद्यतन वार्ताः विदेश मन्त्रालयेन विज्ञाप्यते यत् सोमवासरे श्री नरेन्द्र मोदिना शपथग्रहण समारोहे स्वीय समुपस्थिति विषये षड्भिः दक्षेश देशाध्यक्षैः स्वीकृतिः प्रदत्ता केवलं पाकिस्तान पक्षतः सन्दर्भेऽस्मिन् पुष्टिः प्रतीक्षिता अस्ति अपरतः रशिया राष्ट्रपतिः व्लादिमीर पुतिनः अपि भावि प्रधानमन्त्रिणं नरेन्द्र मोदिनं सद्यः सम्पन्नेषु लोकसभा निर्वाचनेषु अभूतपूर्व विजयार्थं भूरिशः अभिनन्दितवान् दूरभाषिके संक्षिप्त सम्भाषणे नेतृद्वयेन देशद्वय मध्ये परम्परागतं मैत्री सम्बन्धं भूयोऽपि दृढतरीकर्तुं प्रतिबद्धता प्रकाशिता चाइना देशेन सद्यो निर्वाचिताय भावी प्रधानमन्त्रिणे श्री नरेन्द्र मोदिने गतदिवसे औपचारिकतया वर्धापनाः प्रदत्ताः सहैव तेन प्रोक्तं यदसौ देशः नूतन प्रशासनेन सार्धं रणनैतिकम् अन्यविधं च सहभागित्वं सुदृढीकर्तुं सर्वथा समुद्यतोऽस्ति अफगानिस्ताने हेरात नगरस्थे भारतीय दूतावासे ह्यो महती प्रत्युषे उग्रवादिभिः दुरापादिते सहसाक्रमणे भारत अफगान सुरक्षाबलैः चत्वारः आतंकवादिनो व्यापादिताः आक्रमणेऽस्मिन् भारत अफगान पक्षतः न कापि क्षतिः सूच्यते केन्द्रे प्रशासन संघटन विषयिणी चर्चा सम्प्रति भाजपा दले परां काष्ठां स्पृशति सन्दर्भेऽस्मिन् भावि प्रधानमन्त्री श्री नरेन्द्र मोदी गतदिवसे दलस्य अध्यक्षेण राजनाथ सिंहेन अन्यैः वरिष्ठ नेतृभिश्च सार्धं सुदीर्घं मन्त्रणोपवेशनम् आचरत् सूत्रैः समुदीरितं यद् महत्वपूर्णे अस्मिन् उपवेशने मोदिनो मन्त्रिमण्डल स्वरूप विषये विस्तरतः चर्चा जाता दिल्ल्याः पटियाला हाउस न्यायालयेन नितिन गडकरी मानहानि प्रकरणे आपदल प्रमुखः अरविन्द केजरीवालः गतदिवसे पुनः चतुर्दश दिवसावधये न्यायायिक निग्रहणे प्रेषितः आपदलेन प्रोच्यते यत् तत् सम्प्रति उच्च न्यायालये अध्यर्थनां प्रस्तुष्यति कृष्णधन सम्बद्धानां समेषां प्रकरणानां अन्वीक्षण निरीक्षणार्थम् एकस्य विशिष्टवृन्दस्य संघटनाय सर्वोच्च न्यायालयः केन्द्राय भूयोऽपि सप्ताहवधिं प्रायच्छत् न्यायालयेन निर्दिष्टं यत् एभिः प्रकरणैः सम्बद्धानि सकलानि प्रमाणजातानि राजस्वविभागस्य सचिवस्तरीयाधिकारिणः सुरक्षिते संरक्षणे स्थापनीयानि बिहारस्य नूतन मुख्यमन्त्रिणा जीतनराम मांझिना गतदिवसे राज्य विधानसभायां विश्वासमतानि समासादितानि अनेन सहैव सम्प्रति बिहारे राजनीतिः कामपि नितरां नूतनां दिशां गृहीतवती कदाचित् परस्परम् अहिनकुलायतौ लालूनीतिशौ सम्प्रति परमां मैत्रीम् उपगतौ स्तः सीरियायां प्रथमतया प्रचारकार्येषु लग्नाञ्चनान् अभिलक्ष्य गतदिवसे विद्रोहिभिः भीषणम् आक्रमणं विधाय ऊनचत्वारिंशत् जनाः व्यापादिताः आक्रमणेऽस्मिन् द्विशताधिकाः जनाः व्रणिताः अपि सञ्जाताः तत्र देशे आगामि मासस्य तृतीये दिनाङ्के राष्ट्रपतिनिर्वाचनं निर्धारितम् अस्ति अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत् श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः शुभमस्तु तावत्